शाश्वत तीर्थ सिद्ध क्षेत्र श्री सम्मेद शिखर जी की पुण्य धरा पर निर्मित हो गया है एक अद्भुत कीर्तिमान। परम पूज्य सिंहरथ प्रवर्तक त्रिलोक तीर्थ प्रणेता समाधिस्थ आचार्य श्री विद्याभूषण सन्मति सागर जी महाराज, परम पूज्य समाधिस्थ सराको धारक आचार्य श्री ज्ञान सागर जी महाराज एवं परम पूज्य चर्या शिरोमणि आचार्य श्री विशुद्ध सागर जी महाराज के मंगल आशीर्वाद से विश्व इतिहास के प्रथम अद्वितीय एवं अलौकिक अनुपम कृति श्री त्रिकाल चौबीसी गणधर जिनालय एवं शनि ग्रह अरिष्ट निवारक श्री मुनि सुव्रतनाथ पूजा भक्ति तीर्थ पर प्रतिदिन हो रहे हैं अनेक मनोवांछित विधान व प्रभु शांति धारा जिन धर्म गौरव कंठ कोकिला परम विदुषी पूजनीय शुल्लिका 105 पूजा भूषण भक्ति भूषण माता जी के पावन सानिध्य में इस कल्याणकारी महानुष्ठान में सम्मिलित हो। आप भी अपनी चंचला लक्ष्मी का सदुपयोग कर अपने जीवन को सफल बनाएं। एक माह की शांति धारा मात्र 11,000 रूपए, 15 दिन की शांति धारा मात्र 5,500 रूपए, एक गणधर प्रतिमा 5,100 रूपए, सिंहासन शांति धारा 2,100 रूपए, एक दिन की शांति धारा 1,100 रूपए, आहार दान ज्ञान दान प्रतिदिन 1,100 रूपए, एक सप्ताह की शांति धारा मात्र 5,100 रूपए। संपर्क सूत्र 8799770070। स्थान तारण भवन के पास, मधुबन, श्री सम्मेद शिखर जी, झारखंड। ओम ह्रीं श्रीं क्लीं ऐं अरं भं वं मं मं हं हं सं सं तं तं पं पं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्राव्य द्राविणमूर्ति भगवते श्रीमते पवित्र तलजलेन जलिनाभिषञ्चे नमः जलिनाभिषञ्चे नमः जलिनाभिषञ्चे नमः। ओम ह्रीं विश्वादि वीरान चतुर्थंकर जलेनाभिषिञ्चे नमः। ओम ह्रीं क्रोम रासनी रश्मिबारक श्री मुनि सुव्रतनाथाय नमः। सर्वशांतिं कुरु। ॐ नमः सीतिभे श्रीवीतरागाय नमः। ॐ नमो रियन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायनं नमो लोहे सव्यसावनं चत्तारि मङ्गलं रियन्ता मङ्गलं सिद्धा मङ्गलं साव मङ्गलं केवली पणतो धम्मो मङ्गलं चत्तारि लोकोत्मा रियन्ता लोकोत्मा सिद्धा लोकोत्मा साव लोकोत्मा केवली पणतो धम्मो लोकोत्मा चत्तारि शरणं पवजामि अरिहन्ते शरणं पवजामि सिद्धे शरणं पवजामि साहु शरणं पवजामि केवली पणतो धम्मं शरणं पवजामि। ॐ ह्रीं अनादिमूलमन्त्रेभ्यो नमः। सर्वशान्तिं तुष्टिं पुष्टिं च कुरु कुरु। ॐ नमो रते भगवते प्रीक्षण शेष दोष कल्मषाय दिव्य देवजोमूर्ति नमः। शांतिनाथाय शांतिक्राय सर्वविघ्न प्रनाशनाय सर्वरोगमृत्यु विनाशनाय सर्वप्रक्षुद्रपद्र विनाशनाय सर्वक्षाम डामर विनाशनाय। ॐ राम ह्रीं रूं रौं रः अ सी आ उ सा सर्वशान्तिं तुष्टिं पुष्टिं च कुरु कुरु। ॐ रूं छू फट किटी किटी घाते घाते पर विघ्नान स्फुटे स्फुटे सहस्कर्णान कुरु कुरु पर मुद्रान झिन झिन पर मित्रान भिन भिन क्ष क्ष भव हम फट सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीं क्लीं अर्हं अ सी आ उ सा अनाहत विद्यै नमोर्यन्तानं रौं सर्वशान्तिं कुरु कुरु। ॐ आरां सीरीं आह्रूं ओरौं साहरा जगदां विनाशनाय रौं सर्वशान्तिनाथाय नमः। सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्री शान्तिनाथाय अशोकतरु सत्प्रातिहार्य मंडिताय अशोक तरु सत्प्रात्यारे शोभन पद प्रदाय हमल व्रीं बीजाय सर्वोदय शांतिक्राय नमः। सर्वशांतिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय सुरपुष्पवृष्टि सत्प्रातिहार्य मंडिताय सुरपुष्पवृष्टि सत्प्रातिहारे शोभन पद प्रदाय भमल व्रीं बीजाय सर्वदोष शांतिक्राय नमः। सर्वशांतिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय दिव्यध्वनि सत्प्रातिहार्य मंडिताय दिव्यध्वनि सत्प्रातिहार्य शोभन पद प्रदाय ममल व्रीं बीजाय सर्वदोष शांतिक्राय नमः। सर्वशांतिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय चाम्रोज्ज्वलन सत्प्रातिहार्य मंडिताय चाम्रोज्ज्वलन सत्प्रातिहार्य शोभन पद प्रदाय रमल व्रीं बीजाय सर्वोदय शांतिक्राय नमः। सर्वशांतिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय शांतिनाथाय सिंहासन प्रतिहार्य सत्प्रातिहार्य मंडिताय सिंहासन सत्प्रातिहार्य शोभन पद प्रदाय मम व्रीं बीजाय सर्वोदय शांतिक्राय नमः। सर्वशांतिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय भामंडल सत्प्रातिहार्य मंडिताय भामंडल सत्प्रातिहार्य शोभन पद प्रदाय झमल व्रीं बीजाय सर्वोदय शांतिक्राय नमः। सर्वशांतिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय छत्रत्रय सत्प्रातिहार्य मंडिताय छत्रत्रय सत्प्रातिहार्य शोभन पद प्रदाय समल व्रीं बीजाय सर्वोदय शांतिक्राय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय धुंधभी सत प्रातिहार्य मंडिताय धुंधभी सत प्रातिहार्य शोभन पद प्रदाय कमल व्यूम बीजाय सर्वतः शांतिक्राय नमः सर्विं शांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय प्रातिहार्य असहिताय बीजाष्ट मंडन मंडिताय सर्विघ्न विनाशनाय शांतिकराय नमः सर्व शांतिं कुरु कुरु। तव भक्ति प्रसादात पूर्वराज्ये गेहे पदभ्रष्टोद्भव उपद्रव दारिद्रोद्भव उपद्रव स्वचक्र पर चक्रोद्भव उद्भव उपद्रव प्रचंड पवनानल जलोद्भव उपद्रव शाकनी डाकनी भूत पिशाच कृतो उपद्रव दुर्भिक्ष व्यापार वृद्धि रहित उपद्रवाणां विनाशनं भवतु। सर्व शांति धारा करता रहा पुजारीगण सर्व साधु संतों के त्यागी के स्वास्थ्य लाभ हेतु श्री महासभा अध्यक्ष श्री गजराज जी गंगवाल, गंगवाल परिवार दिल्ली निवासी मंगल भवतु। Jinvani channel chairman Shri Neeraj Jain, Sonal Jain सपरिवार आगरा निवासी मंगल भवतु। स्वर्गीय श्री माणिकचंद जी सुपुत्र भागचंद स्वरूप जितेंद्र ज्ञानचंद इम्फाल निवासी पहाड़िया परिवार मंगल भवतु। श्री फूलचंद पवन पन्ना देवी सेठी विनय शर्मिला विकास रीमा विवेक संध्या विशाल अनीता सेठी सेठी परिवार कलकत्ता निवासी डीमापुर सर्वमंगल भवतु। श्री सुधीर जैन अविनाश जैन विनीता जैन लेक वर्षा जैन लेक डाउन कलकत्ता निवासी मंगल भवतु। श्री नरेंद्र जैन रेखा जैन आकांक्षा जैन के रोग निवारण हेतु अनुज अद्विक सिद्धार्थ गुड़गावा निवासी मंगल भवतु। श्री सुगनचंद भगवती देवी झांझरी के स्वास्थ्य लाभ हेतु विजय अजय झांझरी परिवार डीमापुर निवासी भीलवाड़ा मंगल भवतु। श्री चंद्र प्रकाश जेजानी पुष्पलता जेजानी मेहुल रुचिता संदीप आशमा आर्यन शमिका स्पार्कल विवान जेजानी परिवार नागपुर निवासी मंगल भवतु। श्रीमती शशिवाला जैन श्री सुधीर जैन विनीता जैन अविनाश वर्षा लेक डाउन ओम श्री शशिवाला जैन पुत्र दीपक धर्मपत्नी आसमा सृष्टि मैत्री जैन राधेपुरी दिल्ली निवासी मंगल भवतु। श्री शिखर चंद जैन बाकलीवाल मुन्नी देवी राजेश रिंकी ललित सोनिका हर्षिता वीर भुविक बाकलीवाल परिवार डीमापुर निवासी मंगल भवतु। श्रीमती रविकांता जैन के स्वास्थ्य लाभ हेतु स्वर्गीय श्री महेश जैन की पुण्य स्मृति में मुकेश नीलिमा निर्णय सोनम गर्भित संजालिका निहित नूपुर अंकित टियारा कलकत्ता वाले सरस्वती विहार दिल्ली निवासी मंगल भवतु। डॉक्टर प्रद्युमन जैन श्रीमती ममता जैन सिंघई प्रशांत रूपाली अभिषेक रोहन सपरिवार नौगांव छतरपुर मंगल भवतु। स्वर्गीय श्री फूलचंद जैन डगली देवी झांझरी की पुण्य स्मृति में अजय विजय झांझरी प्रदीप नरेश सुनील ललित मुकेश झांझरी परिवार मोहित साड़ी परिवार मंगल भवतु। श्री भागचंद जैन श्रीमती इंदिरा देवी समस्त परिवार पुत्र पुत्र वधु नरेश शर्मिला मनीष रिमझिम रजनी अमित अंकुश हर्षिता संपूर्ण परिवार मुंबई निवासी मंगल भवतु। श्री धर्मा जैन प्रेम कुमारी तनिष दिया जैन सेठी परिवार विजयनगर आसाम निवासी मंगल भवतु। श्री शांतिरस्तु तथास्तु पुष्टिरस्तु तथास्तु समृद्धिरस्तु तथास्तु कल्याणमस्तु तथास्तु सुखमस्तु तथास्तु अभिवृद्धिरस्तु तथास्तु दीर्घायुरस्तु तथास्तु कुलगोधनानि सदा सन्तु तथास्तु सद्धर्म श्रीबल आयु आरोग्यैश्वर्य अभिवृद्धिरस्तु तथास्तु संपूजिकानां प्रतिपालिकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांतिं भगवत् जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री पार्श्वनाथ पूजा भक्ति संघ श्री त्रिकाल चौबीसी गणधर जिनालय एवं शनि ग्रह अरिष्ट निवारक श्री मुनि सुब्रतनाथ जिनालय पूजा भक्ति तीर्थ मधुबन, श्री 24 समप शरण पूजा भक्ति तीर्थ सोना गिरजी।